ओम श्री गणेशाय नमः। ओम शं शनैश्चराय नमः। ओम हं हनुमते नमः। श्री शनि स्तोत्रम्। या पुरा राजभ्रष्टाय नलाय प्रददोऽखिलम् स्वप्ने शौरि स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनं प्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीलवर्णाञ्जननीलकाय स्मृत्वा रहस्वं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने या एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने पश्य न जायते। गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनिदामनि चैव कंकाली कलहप्रिया कलहि कंटकी चापि अजामहिषुतुरङ्गमा। नमामि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति शुभ सौभाग्यवर्धते। तस्याः दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। राजभ्रष्टाय नलाय प्रददोऽखिलम् स्वप्ने शौरि स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनं प्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय नीलवर्णाञ्जननीलकाय स्मृत्वा रहस्वं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने या एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने पश्य न जायते। गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन।
ध्वजनी दामनी चैव कंकाली कलह प्रिया कलहि कंटकी चापी अजामहि सुतुरंगमा नमामि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति शुभ सौभाग्य वर्धते तस्याः दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते राजभ्रष्टाय नलाय प्रददोऽखिलम् स्वप्ने शौरि स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनं प्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय नीलवर्णाञ्जननीलकाय स्मृत्वा रहस्वं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने या एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्ने पश्य न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन ध्वजनी दामनी चैव कंकाली कलह प्रिया कलहि कंटकी चापी अजामहि सुतुरंगमा नमामि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति शुभ सौभाग्य वर्धते तस्याः दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते राजभ्रष्टाय नलाय प्रददोऽखिलम् स्वप्ने शौरि स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनं प्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय नीलवर्णाञ्जननीलकाय स्मृत्वा रहस्वं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने या एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्ने पश्य न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रोऽन्तको यमः
शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन ध्वजनी दामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजामहि सुतुरंगमा नमामि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति शुभ सौभाग्य वर्धते तस्याः दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते राजभ्रष्टाय नलाय प्रददोऽखिलम् स्वप्ने शौरि स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनं प्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय नीलवर्णाञ्जननीलकाय स्मृत्वा रहस्वं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने या एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्ने पश्य न जायते गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चर कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन ध्वजनी दामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजामहि सुतुरंगमा नमामि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति शुभ सौभाग्य वर्धते तस्याः दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते राजभ्रष्टाय नलाय प्रददोऽखिलम् स्वप्ने शौरि स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनं प्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय नीलवर्णाञ्जननीलकाय स्मृत्वा रहस्वं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने या एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्ने पश्य न जायते
गार्गेय कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौर्ये कृता पीडा न भवति कदाचन ध्वजनी दामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषु तुरंगमा नमामि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति शुभ सौभाग्य वर्धते तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते।